श्री आदित्य हृदय स्तोत्र विनियोगः। ओम अस्य श्री आदित्य हृदय स्तोत्र मंत्रस्य श्री कृष्ण ऋषिः श्री सूर्यात्मा त्रिभुवनेश्वरो देवता अनुष्टुप् छन्दः हरितहयरथं दिवाकरं गृह्णरिति बीजम्। ओम नमो भगवते जितवैश्वानर जात वेदसे इति शक्तिः। ओम नमो भगवते आदित्याय नमः इति कीलकम्। ओम अग्निगर्भ देवता इति मंत्रः। ओम नमो भगवते तुभ्यमादित्याय नमो नमः। श्री सूर्य नारायण प्रीत्यर्थं जपे विनियोगः। भास्वद्रत्नाढ्यमौलिः स्फुरद्धरुचां रञ्चितश्चारुकेशो भास्वान्यो दिव्यतेजाः करकमलयुतः स्वर्णवर्णः प्रभाभिः। विश्वाकाशावकाशाग्रहपतिशिखरे भाति यश्चोदयाद्रौ सर्वानन्दप्रदाता हरिहरनमितः पातु मां विश्वचक्षुः। पूर्वमष्टदलं पद्मं प्रणवादिप्रतिष्ठितं मायाबीजं दलाष्टाग्रे यन्त्रमुद्धारयेदिति। आदित्यं भास्करं भानुं रविं सूर्यं दिवाकरं मार्तण्डं तपनं चेति दलेष्वष्टसु योजयेत्। दीप्ता सूक्ष्मा जया भद्रा विभूतिर्विमला तथा अमोघा विद्युता चेति मध्ये श्रेः सर्वतोमुखी। सर्वज्ञः सर्वगश्चैव सर्वकारणदेवता सर्वेशं सर्वहृदयं नमामि सर्वसाक्षिणं। सर्वात्मा सर्वकर्ता च सृष्टिजीवनपालकः हितः स्वर्गापवर्गश्च भास्करेश नमोऽस्तुते। नमो नमस्तेस्तु सदा विभावसो सर्वात्मने सप्तहयाय भानवे। अनन्तशक्तिरमणिभूषणेन ददश्व भुक्तिं मम मुक्तिमव्ययाम्। अर्कं तु मूर्ध्नि विन्यस्य ललाटे तु रविं न्यसेत्। विन्यसेन्नेत्रयोः सूर्यं कर्णयोश्च दिवाकरं नासिकायां न्यसेत् भानुं मुखे वै भास्करं न्यसेत्। पर्जन्यमोष्टयोश्चैव तीक्ष्णं जिह्वान्तरे न्यसेत्। सुवर्णरेतसमकण्ठे स्कन्धयोनीतिग्मतेजसं बाह्वोस्तु पूषणं चैव मित्रं वै पृष्ठतो न्यसेत्। वरुणं दक्षिणे हस्ते त्वष्टारं वामतः करे हस्तावुष्णकरः पातु हृदयं पातु भानुमान्। उदरे तु यमं विद्या दादित्यं नाभिमण्डले कट्यां तु विन्यसेद्वंशं रुद्रमूर्वोस्तु विन्यसेत्। जान्वोस्तु गोपतिं न्यस्य सवितारं जङ्घयोः पादयोश्च विवस्वन्तं गुल्फयोश्च दिवाकरं। बाह्यतस्तु तमोध्वंस भगमभ्यन्तरे न्यसेत्। सर्वाङ्गेषु सहस्रांशुं दिग्विदिक्षु भगन्यसेत्। एष आदित्यविन्यासो देवानामपि दुर्लभः। इमं भक्त्या नसेत् पार्थ स याते परमां गतिं। कामक्रोधकृतात् पापान् मुच्यते नात्र संशयः। सर्पादपि भयं नैव संग्रामेषु पथिष्वपि। रिपुसङ्कटकालेषु तथा चोरसमागमे त्रिसन्ध्यं जपतो न्यासं महापातकनाशनं। विस्फोटकसमुत्पन्नं तीव्रज्वरसमुद्भवं शिरोरोगं नेत्ररोगं सर्वव्याधिविनाशनं। कुष्ठव्याधिस्तथा दद्रु रोगाश्च विविधाश्च ये जपमानस्य नश्यन्ति शृणु भक्त्या तदर्जुनम्। आदित्यो मन्त्रसंयुक्तम् आदित्यो भुवनेश्वरः। आदित्यान्नापरो देवो यादित्यः परमेश्वरः। आदित्यमर्चयेत् ब्रह्मा शिव आदित्यमर्चयेत्। यदादित्यमयं तेजो मम ते दत्तदर्जुनम्। आदित्यं मन्त्रसंयुक्तम् आदित्यं भुवनेश्वरम्। आदित्यं ये प्रपश्यन्ति मां पश्यन्ति न संशयः।
त्रिसन्ध्यमर्चयेत् सूर्यं स्मरेद् भक्त्या तु यो नरः न स पश्यति दारिद्र्यं जन्म जन्म निजार्जुन एतत्ते कथितं पार्थ आदित्य हृदयं मया शृण्वन्मुक्तश्च पापेभ्यः सूर्यलोके महीयते नमो भगवते तुभ्यम् आदित्याय नमो नमः आदित्यः सविता सूर्यः खगः पूषा गभस्तिमान् सुवर्णः स्फटिको भानुः स्फुरितो विश्वतापनः रविर्विश्वो महातेजाः सुवर्णः सुप्रबोधकः हिरण्यगर्भस्त्रिशिरास्तपनो भास्करो रविः मार्तण्डो गोपतिः श्रीमान् कृतज्ञश्च प्रतापवान् तमिस्रः भगो हंसो नासत्यश्च तमोनुदः शुद्धो विरोचनः केशी सहस्रांशुर्महाप्रभुः विवश्वान् पूषणो मृत्युर्मिहिरो जामदग्निजित धर्मरश्मिः पतङ्गश्च शरण्यो मित्रः तपः दुर्विज्ञेय गतिः शूरस्तेजोरश्मिर्महायशाः शम्भुस्त्रिश्चाङ्गदः सौम्यो हव्यकव्यप्रदायकः अंशुमानुत्तमो देव ऋग्यजः साम एव च हरिदश्वस्तमोदारः सप्त सप्तिर्मरीचिमान् अग्निगर्भोद्धृते पुत्रः शम्भुस्तिमिर्नाशनः पूषा विश्वेम्भरो मित्रः सुवर्णः सुप्रतापवान् आतपे मण्डले भास्मास्तपनः सर्वतापनः कृतविश्वो महातेजः सर्वरत्नामयोद्भवः अक्षरश्चैव प्रभाकर विभाकरौ चन्द्रश्चन्द्राङ्गदः सौम्यो हव्यकव्यप्रदायकः अंगारको गदोगस्ति रक्तङ्गश्चाङ्गवर्धनः बुधो बुद्धासनो बुद्धिर् बुद्धात्मबुद्धिवर्धनः बृहद्भानुर्बृहद्भासो बृहद्धामा बृहस्पतिः शुक्लस्त्वं शुक्लरेतास्त्वं शुक्लाङ्गः शुक्लभूषणः शक्तिमान् शनिरूपस्त्वं शनिर्गच्छति सर्वदा अनादिरादिरादित्यस्तेजोराशिर्महातपाः अनादिरादिरूपस्त्वम् आदित्यो दिक्पतिर्यमः भानुमान् भानुरूपस्त्वं श्वरभानुर्भानुदीप्तिमान् धूम्रकेतुर्महाकेतुः सर्वकेतुरनुत्तमः तिमिरावरणः शम्भुः सृष्टा मार्तण्ड एव च नमः पूर्वाय गिरगे पश्चिमाय नमो नमः नमोत्तराय गिरगे दक्षिणाय नमो नमः श्री सूर्य कवच स्तोत्र याज्ञवल्क्य उवाच शृणुष्व मुनिशार्दूल सूर्यस्य कवचं शुभम् शरीरारोग्यदम दिव्यम् सर्वसौभाग्यदायकम् देदीप्यमानमुकुटम् स्फुरन्मकरकुण्डलम् ध्यात्वा सहस्रकिरणम् स्तोत्रमेतदुदीरयेत् शिरो मे भास्करः पातु ललाटं मे मितद्युतिः नेत्रे दिनमणिः पातु श्रवणे वासरेश्वरः घ्राणं घर्मघृणिः पातु वदनं वेदवाहनः जिह्वां मे मानदः पातु कंठं वे सुरवन्दितः स्कन्धौ प्रभाकरः पातु वक्ष्यः पातु जनप्रियः पातु पादौ द्वादशात्मा सर्वाङ्गं सकलेश्वरः सूर्यरक्षात्मकमस्तोत्रम् लिखित्वा भूर्जपत्रके दधाति यः करे तस्य वशगाः सर्वसिद्धयः सुस्नातो यो जपेत् सम्यग् योधीते स्वस्थमानसः सरोगमुक्तो दीर्घायुः सुखं पुष्टिं च विन्दति विनियोगः ओम अस्य श्री आदित्य हृदय स्तोत्र मंत्रस्य श्री कृष्ण ऋषिः श्री सूर्यात्मा त्रिभुवनेश्वरो देवता अनुष्टुप् छन्दः हरितः रथं दिवाकरं घृणरिति बीजम् ओम नमो भगवते जितवैश्वानरजात वेदसे इति शक्तिः ओम नमो भगवते आदित्याय नमः इति कीलकम्
ओम अग्निगर्भदेवता इति मंत्रः। ओम नमो भगवते तुभ्यमादित्याय नमो नमः। श्री सूर्य नारायण प्रीत्यर्थं जपे विनियोगः। भास्वद्रत्नाढ्यमौलिः स्फुरद्धरुचां रञ्चितश्चारुकेशो भास्वान्यो दिव्यतेजाः करकमलयुतः स्वर्णवर्णः प्रभाभिः। विश्वाकाशावकाशाग्रहपतिशिखरे भाति यश्चोदयाद्रौ सर्वानन्दप्रदाता हरिहरनमितः पातु मां विश्वचक्षुः। पूर्वमष्टदलं पद्मं प्रणवादिप्रतिष्ठितं मायाबीजं दलाष्टाग्रे यन्त्रमुद्धारयेदिति। आदित्यं भास्करं भानुं रविं सूर्यं दिवाकरं मार्तण्डं तवनं चेति दलेष्वष्टसु योजयेत्। दीप्ता सूक्ष्मा जया भद्रा विभूतिर्विमला तथा अमोघा विद्युता चेति मध्ये श्रेः सर्वतोमुखी। सर्वज्ञः सर्वगश्चैव सर्वकारणदेवता सर्वेशं सर्वहृदयं नमामि सर्वसाक्षिणं। सर्वात्मा सर्वकर्ता च सृष्टिजीवनपालकः हितः स्वर्गापवर्गश्च भास्करेश नमोस्तुते। नमो नमस्तेस्तु सदा विभावसो सर्वात्मने सप्तहयाय भानवे। अनन्तशक्तिरमणिभूषणेन ददश्व भुक्तिं मम मुक्तिमव्ययाम्। अर्कं तु मूर्ध्नि विन्यस्य ललाटे तु रविं न्यसेत्। विन्यसेन्नेत्रयोः सूर्यं कर्णयोश्च दिवाकरम्। नासिकायां न्यसेत् भानुं मुखे वै भास्करं न्यसेत्। पर्जन्यमोष्टयोश्चैव तीक्ष्णं जिह्वान्तरे न्यसेत्। सुवर्णरेतसमकण्ठे स्कन्धयोनीतिग्मतेजसं बाह्वोस्तु पूषणं चैव मित्रं वै पृष्ठतो न्यसेत्। वरुणं दक्षिणे हस्ते त्वष्टारं वामतः करे हस्तावुष्णकरः पातु हृदयं पातु भानुमान्। उदरे तु यमं विद्या दादित्यं नाभिमण्डले कट्यां तु विन्यसेद्वंशं रुद्रमूर्वोस्तु विन्यसेत्। जान्वोस्तु गोपतिं न्यस्य सवितारं जङ्घयोः पादयोश्च विवस्वन्तं गुल्फयोश्च दिवाकरं। बाह्यतस्तु तमोध्वंस भगमभ्यन्तरे न्यसेत्। सर्वाङ्गेषु सहस्रांशुं दिग्विदिक्षु भगन्यसेत्। एष आदित्यविन्यासो देवानामपि दुर्लभः। इमं भक्त्या नसेत् पार्थ स याति परमां गतिम्। कामक्रोधकृतात् पापान् मुच्यते नात्र संशयः। सर्पादपि भयं नैव सङ्ग्रामेषु पथिष्वपि। रिपुसङ्कटकालेषु तथा चोरसमागमे त्रिसन्ध्यं जपतो न्यासं महापातकनाशनं। विस्फोटकसमुत्पन्नं तीव्रज्वरसमुद्भवं शिरोरोगं नेत्ररोगं सर्वव्याधिविनाशनं। कुष्ठव्याधिस्तथा दद्रु रोगाश्च विविधाश्च ये जपमानस्य नश्यन्ति शृणु भक्त्या तदर्जुनम्। आदित्यो मन्त्रसंयुक्तम् आदित्यो भुवनेश्वरः। आदित्यान्नापरो देवो यादित्यः परमेश्वरः। आदित्यमर्चयेत् ब्रह्मा शिव आदित्यमर्चयेत्। यदादित्यमयं तेजो मम ते दत्तदर्जुन। आदित्यं मन्त्रसंयुक्तम् आदित्यं भुवनेश्वरम्। आदित्यं ये प्रपश्यन्ति मां पश्यन्ति न संशयः। त्रिसन्ध्यमर्चयेत् सूर्यं स्मरेद् भक्त्या तु यो नरः। न स पश्यति दारिद्र्यं जन्म जन्म निजार्जुन। एतत्ते कथितं पार्थ आदित्य हृदयं मया। शृण्वन्मुक्तश्च पापेभ्यः सूर्यलोके महीयते। नमो भगवते तुभ्यम् आदित्याय नमो नमः। आदित्यः सविता सूर्यः खगः पूषा गभस्तिमान्। सुवर्णः स्फटिको भानुः स्फुरितो विश्वदापनः।
रविर्विश्वो महातेजाः सुवर्णः सुप्रबोधकः हिरण्यगर्भस्त्रिशिरास्तपनो भास्करो रविः मार्तण्डो गोपतिः श्रीमान् कृतज्ञश्च प्रतापवान् तमिस्रः भगो हंसो नासत्यश्च तमोनुदः शुद्धो विरोचनः केशी सहस्रांशुर्महाप्रभुः विवश्वान् पूषणो मृत्युर्मिहिरो जामदग्निजित धर्मरश्मिः पतङ्गश्च शरण्यो मित्रः तपः दुर्विज्ञेयगतिः शूरस्तेजो रश्मिर्महायशाः शम्भुस्त्रिश्चाङ्गदः सौम्यो हव्यकव्यप्रदायकः अंशुमानुत्तमो देव ऋग्यजुः एव च हरिदश्वस्तमोदारः सप्त सप्तिर्मरीचिमान् अग्निगर्भोद्धृते पुत्रः शम्भुस्तिमिर्नाशनः पूषा विश्वेम्भरो मित्रः सुवर्णः सुप्रतापवान् आतपे मण्डले भास्मास्तपनः सर्वतापनः कृतविश्वो महातेजः सर्वरत्नामयोद्भवः अक्षरश्चैव प्रभाकर विभाकरौ चन्द्रश्चन्द्राङ्गदः सौम्यो हव्यकव्यप्रदायकः अंगारको गदोगस्ति रक्तंगश्चाङ्गवर्धनः बुधो बुद्धासनो बुद्धात्मबुद्धिवर्धनः बृहद्भानुर्बृहद्भासो बृहद्धामा बृहस्पतिः शुक्लस्त्वं शुक्लरेतास्त्वं शुक्लांगः शुक्लभूषणः शक्तिमान् शनिरूपस्त्वं शनिर्गच्छति सर्वदा अनादिरादिरादित्यस्तेजो राशिर्महातपाः अनादिरादिरूपस्त्वं आदित्यो दिक्पतिर्यमः भानुमान् भानुरूपस्त्वं श्वरभानुर्भानुदीप्तिमान् धूम्रकेतुर्महाकेतुः सर्वकेतुरनुत्तमः तिमिरावरणः शम्भुः सृष्टा मार्तण्ड एव च नमः पूर्वाय गिरगे पश्चिमाय नमो नमः नमोत्तराय गिरगे दक्षिणाय नमो नमः श्री सूर्य कवच स्तोत्र याज्ञवल्क्य उवाच शृणुष्व मुनिशार्दूल सूर्यस्य कवचम् शुभम् शरीरारोग्यदम् दिव्यम् सर्वसौभाग्यदायकम् देदीप्यमानमुकुटम् स्फुरन्मकरकुण्डलम् ध्यात्वा सहस्रकिरणम् स्तोत्रमेतदुदीरयेत् शिरो मे भास्करः पातु ललाटम् मे मितद्युतिः नेत्रे दिनमणिः पातु श्रवणे वासरेश्वरः घ्राणम् घर्मघृणिः पातु वदनं वेदवाहनः जिह्वां मे मानदः पातु कंठं वे सुरवन्दितः स्कन्धौ प्रभाकरः पातु वक्ष्यः पातु जनप्रियः पातु पादौ द्वादशात्मा सर्वांगं सकलेश्वरः सूर्यरक्षात्मकमस्तोत्रं लिखित्वा भूर्जपत्रके दधाति यः करे तस्य वशगाः सर्वसिद्धयः सुस्नातो यो जपेत् सम्यग् योधीते स्वस्थमानसः सरोगमुक्तो दीर्घायुः सुखं पुष्टिं च विन्दति विनियोगः ओम अस्य श्री आदित्य हृदय स्तोत्र मंत्रस्य श्री कृष्ण ऋषिः श्री सूर्यात्मा त्रिभुवनेश्वरो देवता अनुष्टुप् छन्दः हरितः रथं दिवाकरं घृणरिति बीजम् ओम नमो भगवते जितवैश्वानरजात वेदसे इति शक्तिः ओम नमो भगवते आदित्याय नमः इति कीलकम् ओम अग्निगर्भदेवता इति मंत्रः ओम नमो भगवते तुभ्यमादित्याय नमो नमः श्री सूर्य नारायण प्रीत्यर्थं जपे विनियोगः भास्वद्रत्नाढ्यमौलिः स्फुरद्धरुचां रञ्चितश्चारुकेशो भास्वान्यो दिव्यतेजाः करकमलयुतः स्वर्णवर्णः प्रभाभिः विश्वाकाशावकाशाग्रहपतिशिखरे भाति यश्चोदयाद्रौ
सर्वानंद प्रदाता हरिहरनमितः पातु मां विश्वचक्षुः पूर्वमष्टदलं पद्मं प्रणवादि प्रतिष्ठितं माया बीजं दलाष्टाग्रे यन्त्रमुद्धारयेदिति आदित्यं भास्करं भानुं रविं सूर्यं दिवाकरं मार्तण्डं तपनं चेति दलेष्वष्टसु योजयेत् दीप्ता सूक्ष्मा जया भद्रा विभूतिर्विमला तथा अमोघा विद्युता चेति मध्ये श्रेः सर्वतोमुखी सर्वज्ञः सर्वगश्चैव सर्वकारणदेवता सर्वेशं सर्वहृदयं नमामि सर्वसाक्षिणं सर्वात्मा सर्वकर्ता च सृष्टिजीवनपालकः हितः स्वर्गापवर्गश्च भास्करेश नमोऽस्तु ते नमो नमस्तेस्तु सदा विभावसो सर्वात्मने सप्तहयाय भानवे अनन्तशक्तिरमणिभूषणेन ददश्व भुक्तिं मम मुक्तिमव्ययाम् अर्कं तु मूर्ध्नि विन्यस्य ललाटे तु रविं न्यसेत् विन्यसेन्नेत्रयोः सूर्यं कर्णयोश्च दिवाकरं नासिकायां न्यसेद् भानुं मुखे वै भास्करं न्यसेत् पर्जन्यमोष्टयोश्चैव तीक्ष्णं जिह्वान्तरे न्यसेत् सुवर्णरेतसमकण्ठे स्कन्धयोनीतिग्मतेजसं बाह्वोस्तु पूषणं चैव मित्रं वै पृष्ठतो न्यसेत् वरुणं दक्षिणे हस्ते त्वष्टारं वामतः करे हस्तावुष्णकरः पातु हृदयं पातु भानुमान् उदरे तु यमं विद्या दादित्यं नाभिमण्डले कट्यां तु विन्यसेद्वंशं रुद्रमूर्वोस्तु विन्यसेत् जान्वोस्तु गोपतिं न्यस्य सवितारं जङ्घयोः पादयोश्च विवस्वन्तं गुल्फयोश्च दिवाकरं बाह्यतस्तु तमोध्वंस भगमभ्यन्तरे न्यसेत् सर्वाङ्गेषु सहस्रांशुं दिग्विदिक्षु भगन्यसेत् एष आदित्यविन्यासो देवानामपि दुर्लभः इमं भक्त्या नसेत् पार्थ स याति परमां गतिं कामक्रोधकृतात् पापान् मुच्यते नात्र संशयः सर्पादपि भयं नैव संग्रामेषु पथिष्वपि रिपुसङ्कटकालेषु तथा चोरसमागमे त्रिसन्ध्यं जपतो न्यासं महापातकनाशनं विस्फोटकसमुत्पन्नं तीव्रज्वरसमुद्भवं शिरोरोगं नेत्ररोगं सर्वव्याधिविनाशनं कुष्ठव्याधिस्तथा दद्रु रोगाश्च विविधाश्च ये जपमानस्य नश्यन्ति शृणु भक्त्या तदर्जुनम् आदित्यो मन्त्रसंयुक्तम् आदित्यो भुवनेश्वरः आदित्यान्नापरो देवो यादित्यः परमेश्वरः आदित्यमर्चयेत् ब्रह्मा शिव आदित्यमर्चयेत् यदादित्यमयम् तेजो मम ते दत्तदर्जुनम् आदित्यं मन्त्रसंयुक्तम् आदित्यं भुवनेश्वरम् आदित्यं ये प्रपश्यन्ति मां पश्यन्ति न संशयः त्रिसन्ध्यमर्चयेत् सूर्यं स्मरेद् भक्त्या तु यो नरः न स पश्यति दारिद्र्यं जन्म जन्म निजार्जुनम् एतत्ते कथितं पार्थ आदित्यहृदयं मया शृण्वन्मुक्तश्च पापेभ्यः सूर्यलोके महीयते नमो भगवते तुभ्यम् आदित्याय नमो नमः आदित्यः सविता सूर्यः खगः पूषा गभस्तिमान् सुवर्णः स्फटिको भानुः स्फुरितो विश्वतापनः रविर्विश्वो महातेजाः सुवर्णः सुप्रबोधकः हिरण्यगर्भस्त्रिशिरास्तपनो भास्करो रविः मार्तण्डो गोपतिः श्रीमान् कृतज्ञश्च प्रतापवान् तमिस्रः भगो हंसो नासत्यश्च तमोनुदः शुद्धो विरोचनः केशी सहस्रांशुर्महाप्रभुः विवश्वान् पूषणो मृत्युर्मिहिरो जामदग्निजित धर्मरश्मिः पतङ्गश्च शरण्यो मित्रः तपः
दुर्विज्ञेय गतिः शूरस्तेजोरश्मिर्महायशाः शम्भुस्त्रिश्चाङ्गदः सौम्यो हव्यकव्यप्रदायकः अंशुमानुत्तमो देव ऋग्यजः साम एव च हरिदश्वस्तमोदारः सप्त सप्तिर्मरीचिमान् अग्निगर्भोद्धृते पुत्रः शम्भुस्तिमिर्नाशनः पूषा विश्वेम्भरो मित्रः सुवर्णः सुप्रतापवान् आतपे मण्डले भास्वास्तपनः सर्वतापनः कृतविश्वो महातेजः सर्वरत्नामयोद्भवः अक्षरश्चाक्षरश्चैव प्रभाकर विभाकरौ चन्द्रश्चन्द्राङ्गदः सौम्यो हव्यकव्यप्रदायकः अंगारको गदोगस्ति रक्तंगश्चांगवर्धनः बुधो बुद्धासनो बुद्धिर बुद्धात्मबुद्धिवर्धनः बृहद्भानुर्बृहद्भासो बृहद्धामा बृहस्पतिः शुक्लस्त्वं शुक्लरेतास्त्वं शुक्लांगः शुक्लभूषणः शक्तिमान् शनिरूपस्त्वं शनिर्गच्छति सर्वदा अनादिरादिरादित्यस् तेजोराशिर्महातपाः अनादिरादिरूपस्त्वम् आदित्यो दिक्पतिर्यमः भानुमान् भानुरूपस्त्वम् श्वरभानुर्भानुदीप्तिमान् धूम्रकेतुर्महाकेतुः सर्वकेतुरनुत्तमः तिमिरावरणः शम्भुः सृष्टा मार्तण्ड एव च नमः पूर्वाय गिरगे पश्चिमाय नमो नमः नमोत्तराय गिरगे दक्षिणाय नमो नमः। श्री सूर्य कवच स्तोत्र याज्ञवल्क्य उवाच शृणुष्व मुनिशार्दूल सूर्यस्य कवचम् शुभम् शरीरारोग्यदम् दिव्यम् सर्वसौभाग्यदायकम् देदीप्यमानमुकुटम् स्फुरन्मकरकुण्डलम् ध्यात्वा सहस्रकिरणम् स्तोत्रमेतदुदीरयेत् शिरो मे भास्करः पातु ललाटं मे मितद्युतिः नेत्रे दिनमणिः पातु श्रवणे वासरेश्वरः घ्राणं घर्मघृणिः पातु वदनं वेदवाहनः जिह्वां मे मानदः पातु कंठं वे सुरवन्दितः स्कन्धौ प्रभाकरः पातु वक्ष्यः पातु जनप्रियः पातु पादौ द्वादशात्मा सर्वांगं सकलेश्वरः सूर्यरक्षात्मकमस्तोत्रम् लिखित्वा भूर्जपत्रके दधाति यः करे तस्य वशगाः सर्वसिद्धयः सुस्नातो यो जपेत् सम्यग् योधीते स्वस्थमानसः सरोगमुक्तो दीर्घायुः सुखं पुष्टिं च विन्दति।